శ్రీ గురుభ్యో నమః. శ్రీ వెంకటేశ్వర వజ్రకవచం. సాక్షాత్తు శ్రీమన్నారాయణుడు అర్చామూర్తిగా కలియుగంలో అవతరించిన అవతారం శ్రీ వెంకటేశ్వరుడు. తిరుమలలో వెలసిన స్వయంభూ శ్రీస్వామి. ఆ స్వామిని ప్రసన్నం చేసుకోవడానికి పెద్దలు రకరకాల మార్గాలు పేర్కొన్నారు. వాటిలో ఈ వజ్రకవచ పారాయణం ఒకటి. ఈ వజ్రకవచం ఎవరైతే ప్రతినిత్యం పారాయణ చేస్తారో వారికి శ్రీవారి అనుగ్రహం పరిపూర్ణంగా ఉంటుంది. మృత్యుభయం తొలగిపోతుంది. పరిపూర్ణ ఆయురారోగ్యాలను పొందుతారు. ఈ శ్రీ వెంకటేశ్వర వజ్రకవచ స్తోత్రాన్ని వినడం లేదా పఠించడం వలన అనేక ప్రయోజనాలున్నాయి. ఇది భౌతిక, మానసిక మరియు ఆధ్యాత్మిక రక్షణను అందిస్తుందని నమ్ముతారు. ముఖ్యంగా భయాలు, ఆందోళనలు మరియు ప్రతికూల శక్తుల నుండి ఈ స్తోత్రం మనకు రక్షణ కల్పిస్తుంది. పైగా ఈ స్తోత్ర పారాయణ వలన కోరికలు నెరవేరుతాయి. సమస్యలు మరియు కష్టాల నుండి విముక్తి లభిస్తుంది. ఈ స్తోత్రాన్ని మార్కండేయ మహర్షి మనకు అందించారు. ఈ శ్రీ వెంకటేశ్వర వజ్రకవచాన్ని భక్తి శ్రద్ధలతో పారాయణ కానీ శ్రవణం కానీ చేసినచో అత్యుత్తమ ఫలితం లభిస్తుంది. నారాయణం పరబ్రహ్మ సర్వకారణకారణం ప్రపద్యే వెంకటేశాఖ్యం తదేవ కవచం మమ. సహస్రశీర్షా పురుషో వెంకటేశ శిరోవతు ప్రాణేశ ప్రాణనిలయ ప్రాణాన్ రక్షతు మే హరిః. ఆకాశరాట్ సుతానాథ ఆత్మానం మే సదావతు. దేవదేవోత్తమోపాయాద్దేహం మే వెంకటేశ్వరః. సర్వత్ర సర్వకాలేషు మంగాంబాజానిరీశ్వరః. పాలయేన్మాం సదా కర్మ సాఫల్యం నః ప్రయచ్చతు. యయేతద్వజ్రకవచమభేద్యం వెంకటేశితుః. సాయం ప్రాతః పఠేన్నిత్యం మృత్యుంతరతి నిర్భయః. నారాయణం పరబ్రహ్మ సర్వకారణకారణం ప్రపద్యే వెంకటేశాఖ్యం తదేవ కవచం మమ. సహస్రశీర్షా పురుషో వెంకటేశ శిరోవతు ప్రాణేశ ప్రాణనిలయ ప్రాణాన్ రక్షతు మే హరిః. ఆకాశరాట్ సుతానాథ ఆత్మానం మే సదావతు. దేవదేవోత్తమోపాయాద్దేహం మే వెంకటేశ్వరః. సర్వత్ర సర్వకాలేషు మంగాంబాజానిరీశ్వరః. పాలయేన్మాం సదా కర్మ సాఫల్యం నః ప్రయచ్చతు. యయేతద్వజ్రకవచమభేద్యం వెంకటేశితుః. సాయం ప్రాతః పఠేన్నిత్యం మృత్యుంతరతి నిర్భయః. నారాయణం పరబ్రహ్మ సర్వకారణకారణం ప్రపద్యే వెంకటేశాఖ్యం తదేవ కవచం మమ. సహస్రశీర్షా పురుషో వెంకటేశ శిరోవతు ప్రాణేశ ప్రాణనిలయ ప్రాణాన్ రక్షతు మే హరిః. ఆకాశరాట్ సుతానాథ ఆత్మానం మే సదావతు. దేవదేవోత్తమోపాయాద్దేహం మే వెంకటేశ్వరః. సర్వత్ర సర్వకాలేషు మంగాంబాజానిరీశ్వరః. పాలయేన్మాం సదా కర్మ సాఫల్యం నః ప్రయచ్చతు. యయేతద్వజ్రకవచమభేద్యం వెంకటేశితుః. సాయం ప్రాతః పఠేన్నిత్యం మృత్యుంతరతి నిర్భయః. నారాయణం పరబ్రహ్మ సర్వకారణకారణం ప్రపద్యే వెంకటేశాఖ్యం తదేవ కవచం మమ. సహస్రశీర్షా పురుషో వెంకటేశ శిరోవతు ప్రాణేశ ప్రాణనిలయ ప్రాణాన్ రక్షతు మే హరిః. ఆకాశరాట్ సుతానాథ ఆత్మానం మే సదావతు. దేవదేవోత్తమోపాయాద్దేహం మే వెంకటేశ్వరః. सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः। पालयेन्मां सदा कर्मसाफल्यं नः प्रयच्छतु। य एतद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युन्तरति निर्भयः। नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोऽवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट् सुतानाथ आत्मानं मे सदावतु। देवदेवोत्तमोपायाद्देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः। पालयेन्मां सदा कर्मसाफल्यं नः प्रयच्छतु। य एतद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युन्तरति निर्भयः। नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोऽवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट् सुतानाथ आत्मानं मे सदावतु। देवदेवोत्तमोपायाद्देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः। पालयेन्मां सदा कर्मसाफल्यं नः प्रयच्छतु। य एतद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युन्तरति निर्भयः। नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोऽवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट् सुतानाथ आत्मानं मे सदावतु। देवदेवोत्तमोपायाद्देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः। पालयेन्मां सदा कर्मसाफल्यं नः प्रयच्छतु। य एतद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युन्तरति निर्भयः। नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोऽवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट् सुतानाथ आत्मानं मे सदावतु। देवदेवोत्तमोपायाद्देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः। पालयेन्मां सदा कर्मसाफल्यं नः प्रयच्छतु। य एतद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युन्तरति निर्भयः। नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोऽवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट् सुतानाथ आत्मानं मे सदावतु। देवदेवोत्तमोपायाद्देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः। पालयेन्मां सदा कर्मसाफल्यं नः प्रयच्छतु। य एतद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युन्तरति निर्भयः। नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोऽवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट् सुतानाथ आत्मानं मे सदावतु। देवदेवोत्तमोपायाद्देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः। पालयेन्मां सदा कर्मसाफल्यं नः प्रयच्छतु। य एतद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युन्तरति निर्भयः। नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोऽवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट् सुतानाथ आत्मानं मे सदावतु। देवदेवोत्तमोपायाद्देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः। पालयेन्मां सदा कर्मसाफल्यं नः प्रयच्छतु। य एतद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युन्तरति निर्भयः। नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोऽवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट् सुतानाथ आत्मानं मे सदावतु। देवदेवोत्तमोपायाद्देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः। पालयेन्मां सदा कर्मसाफल्यं नः प्रयच्छतु। य एतद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युन्तरति निर्भयः। नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोऽवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट् सुतानाथ आत्मानं मे सदावतु। देवदेवोत्तमोपायाद्देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः। पालयेन्मां सदा कर्मसाफल्यं नः प्रयच्छतु। य एतद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युन्तरति निर्भयः। नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोऽवतु प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट् सुतानाथ आत्मानं मे सदावतु। देवदेवोत्तमोपायाद्देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः। पालयेन्मां सदा कर्मसाफल्यं नः प्रयच्छतु। य एतद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युन्तरति निर्भयः। नारायणं परब्रह्म सर्वकारणकारणम् प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोऽवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट् सुतानाथ आत्मानं मे सदावतु। देवदेवोत्तमोपायाद्देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः। पालयेन्मां सदा कर्मसाफल्यं नः प्रयच्छतु। य एतद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युन्तरति निर्भयः। नारायणं परब्रह्म सर्वकारणकारणम् प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोऽवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट् सुतानाथ आत्मानं मे सदावतु। देवदेवोत्तमोपायाद्देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः। पालयेन्मां सदा कर्मसाफल्यं नः प्रयच्छतु। य एतद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युन्तरति निर्भयः। नारायणं परब्रह्म सर्वकारणकारणम् प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोऽवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट् सुतानाथ आत्मानं मे सदावतु। देवदेवोत्तमोपायाद्देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः। पालयेन्मां सदा कर्मसाफल्यं नः प्रयच्छतु। य एतद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युन्तरति निर्भयः। नारायणं परब्रह्म सर्वकारणकारणम् प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोऽवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट् सुतानाथ आत्मानं मे सदावतु। देवदेवोत्तमोपायाद्देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः। पालयेन्मां सदा कर्मसाफल्यं नः प्रयच्छतु। य एतद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युन्तरति निर्भयः। नारायणं परब्रह्म सर्वकारणकारणम् प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोऽवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट् सुतानाथ आत्मानं मे सदावतु। देवदेवोत्तमोपायाद्देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः। पालयेन्मां सदा कर्मसाफल्यं नः प्रयच्छतु। य एतद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युन्तरति निर्भयः। नारायणं परब्रह्म सर्वकारणकारणम् प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोऽवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट् सुतानाथ आत्मानं मे सदावतु। देवदेवोत्तमोपायाद्देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः। पालयेन्मां सदा कर्मसाफल्यं नः प्रयच्छतु। य एतद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युन्तरति निर्भयः। नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोऽवतु। प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट् सुतानाथ आत्मानं मे सदावतु। देवदेवोत्तमोपायाद्देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः। पालयेन्मां सदा कर्मसाफल्यं नः प्रयच्छतु। य एतद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युन्तरति निर्भयः।